ओं श्रीं ह्रीं क्लीं ग्लौं गं गणपतये नमः। वरवरद सर्वजनन्ये वशमानय स्वाहा। ओं ऐं ह्रीं श्रीं श्रीमात्रे नमः। शिवशक्त्यैकरूपिण्यै ओं नमः शिवाय। ओं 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 श्री गुरुभ्यो नमः। गुरु मुगलचर्ल वेणुगोपाल दत्तात्रेय नमः। ओं श्री गुरुदेवतायै नमः। ओं गुरुग्रहाय नमः। देवानां च ऋषीणां च गुरुं कञ्चन सन्निभं बुद्धिभूतं त्रिलोके च तं नमामि बृहस्पतिम्। ॐ वृषारूढाय विद्महे गृणिहस्ताय धीमहि तन्नो गुरुः प्रचोदयात्। ॐ वृषारूढाय विद्महे घृणिहस्ताय धीमहि तन्नो बृहस्पतिः प्रचोदयात्। ॐ वृषारूढाय विद्महे गृणिहस्ताय धीमहि तन्नो गुरुः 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 प्रचोदयात्। ॐ वृषारूढाय विद्महे गृणिहस्ताय धीमहि तन्नो बृहस्पतिः प्रचोदयात्। ॐ वृषारूढाय विद्महे गृणिहस्ताय धीमहि तन्नो गुरुः प्रचोदयात्। गुरुग्रह स्तोत्रम्। बृहस्पते तारापते ब्रह्मजाते नमोऽस्तु ते। महाबलविभोगीपते मन्धुधनुर्मीनाधिपते महेन्द्राद्युपासिताकृते माधवादिविनुतधीमते सुराचर्यवर्यवज्रधर शुभलक्षणजगत्त्रयगुरो जरादिवर्जिता क्रोधकचजनकाश्रित जनकल्पतरो पुरारिगुरुगुहसम्मोदितपुत्रकारकदीनबन्धो परादिचत्वारि वाक्स्वरूपप्रकाशकदया सिन्धो निरामयाय नीतिकर्त्रे निरङ्कुशाय विश्वभर्त्रे निरञ्जनाय भुवनभोक्त्रे निरंशाय मुखप्रदात्रे बृहस्पते तारापते ब्रह्मजाते नमोऽस्तु ते। बृहस्पते तारापते ब्रह्मजाते नमोऽस्तु ते। महाबलविभोगीपते मन्धुधनुर्मीनाधिपते महेन्द्राद्युपासिताकृते माधवादिविनुतधीमते सुराचर्यवर्यवज्रधर शुभलक्षणजगत्त्रयगुरो जरादिवर्जिता क्रोधकचजनकाश्रितजनकल्पतरो पुरारिगुरुगुहसम्मोदिता पुत्रकारकदीनबन्धो परादिचत्वारि वाक्स्वरूपप्रकाशकदया सिन्धो
निरामयाय नीतिकर्त्रे निरङ्कुशाय विश्वभद्रे निरञ्जनाय भुवनभोक्त्रे निरंशाय मखत्प्रधात्रे बृहस्पते तारापते ब्रह्मजाते नमोऽस्तु ते। बृहस्पते तारापते ब्रह्मजाते नमोऽस्तु ते। महाबलविभोगीष्पते मन्दुधनुर्मीनाधिपते महेन्द्राद्युपासिताकृते माधवादिविनुतधीमते सुराचिर्यवर्यवज्रधरसुबलक्षणजगत्त्रयगुरो जरादिवर्जिता क्रोधकचजनकाश्रितजनकल्पतरो पुरारिगुरुगुहसम्मोदितपुत्रकारकदीनबन्धो परादिचत्वारि वाक्स्वरूपप्रकाशकदया सिन्धो निरामयाय नीतिकर्त्रे निरङ्कुशाय विश्वभद्रे निरञ्जनाय भुवनभोक्त्रे निरंशाय मखप्रधात्रे बृहस्पते तारापते ब्रह्मजाते नमोऽस्तु ते। बृहस्पते तारापते ब्रह्मजाते नमोऽस्तु ते। बृहस्पते तारापते ब्रह्मजाते नमोऽस्तु ते। गुरु अष्टकम् जन्मानेकशतै सदादरयुजा भक्त्या समाराधितो भक्त्यैर्वैदिकलक्षणेन विधिना सन्तुष्ट ईश स्वयं साक्षात् श्रीगुरुरूपमेत्य कृपया दृग्गोचरसन् प्रभुः सत्वं साधु विभोज्य तारयति तान् संसारदुःखार्णवान् शरीरं स्वरूपं तथा वाक्कलत्रं यशश्चारुचित्रं धनं मेरुतुल्यं मनश्चेन्नलग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् कलत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवान् सर्वमेतद्विजातं मनश्चेन्नलग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् षडङ्गादिवेदो मुखे शास्त्रविद्या कवित्वादिगद्यं सुपद्यं करोति मनश्चेन्नलग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् विदेशेषु मान्यः स्वदेशेषु धन्यः सदाचारवृत्तेषु मत्तो न चान्यः मनश्चेन्नलग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् समामण्डले भूपभूपालबृन्दै सदा सेवितं यस्य पादारविन्दं मनश्चेन्नलग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किं यशो मे गतं दिक्षुदानप्रताप जगद्वस्तु सर्वं करे यत्प्रसादात् मनश्चेन्नलग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् न भोगो न योगो न वा वाजिराजो न कान्तामुखेनैव वित्तेषु चित्तं मनश्चेन्नलग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् अरण्येन वाच्यस्य गृहेण कार्येण देहे मनो वर्तते मे त्वनर्ये मनश्चेन्नलग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किं गुरोरष्टकं यः पठेत् पुण्यदेहि यतिर्भूपतिर्ब्रह्मचारी च गेहि
लभेद्वाञ्छितार्थं पदं ब्रह्मसंज्ञो गुरोरुक्तवाक्ये मनो यस्य लग्नो गुरुब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः गुरुब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः गुरुब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः गुरुब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः गुरुब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः गुरुब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः ॐ गुरुदेवाय विद्महे देवपूज्याय धीमहि तन्नो गुरुः प्रचोदयात् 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 ॐ वृषारूढाय विद्महे गृणिहस्ताय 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 धीमहि तन्नो गुरुः प्रचोदयात् ॐ गुरुदेवाय विद्महे देवपूज्याय धीमहि तन्नो गुरुः प्रचोदयात् ॐ वृषारूढाय विद्महे गृणिहस्ताय धीमहि तन्नो गुरुः प्रचोदयात् ॐ गुरुदेवाय विद्महे देवपूज्याय धीमहि तन्नो गुरुः प्रचोदयात् ॐ वृषारूढाय विद्महे गृणिहस्ताय धीमहि तन्नो गुरुः प्रचोदयात्
ॐ गुरुदेवाय विद्महे देवपूज्याय धीमहि तन्नो गुरुः प्रचोदयात्। ॐ वृषारूढाय विद्महे गृणिहस्ताय धीमहि तन्नो गुरुः प्रचोदयात्। ॐ गुरुदेवाय विद्महे देवपूज्याय धीमहि तन्नो गुरुः प्रचोदयात्। ॐ वृषारूढाय विद्महे गृणिहस्ताय धीमहि तन्नो गुरुः प्रचोदयात्। ॐ गुरुदेवाय विद्महे देवपूज्याय धीमहि तन्नो गुरुः प्रचोदयात्। ॐ वृषारूढाय विद्महे गृणिहस्ताय धीमहि तन्नो गुरुः प्रचोदयात्। ॐ गुरुदेवाय विद्महे देवपूज्याय धीमहि तन्नो गुरुः प्रचोदयात्। ॐ वृषारूढाय विद्महे गृणिहस्ताय धीमहि तन्नो गुरुः प्रचोदयात्। ॐ गुरुदेवाय विद्महे देवपूज्याय धीमहि तन्नो गुरुः प्रचोदयात्। ॐ वृषारूढाय विद्महे गृणिहस्ताय धीमहि तन्नो गुरुः प्रचोदयात्। ॐ गुरुदेवाय विद्महे देवपूज्याय धीमहि तन्नो गुरुः प्रचोदयात्। ॐ वृषारूढाय विद्महे गृणिहस्ताय धीमहि तन्नो गुरुः प्रचोदयात्। ॐ गुरुदेवाय विद्महे देवपूज्याय धीमहि तन्नो गुरुः प्रचोदयात्। ॐ वृषारूढाय विद्महे गृणिहस्ताय धीमहि तन्नो गुरुः प्रचोदयात्। ॐ गुरुदेवाय विद्महे देवपूज्याय धीमहि तन्नो गुरुः प्रचोदयात्। ॐ वृषारूढाय विद्महे गृणिहस्ताय धीमहि तन्नो गुरुः प्रचोदयात्। लोकाः समस्ताः सुखिनो भवन्तु। लोकाः समस्ताः सुखिनो भवन्तु। लोकाः समस्ताः सुखिनो भवन्तु। ॐ शान्ति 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 स्वस्ति।